Chapter 18, Sloka 60. Swabhavajena Kaunteya, Swabhavajena Kaunteya, Swabhavajena Kaunteya, Nibattasvena Karmana, Nibattasvena Karmana, Nibattasvena Karmana, Swabhavajena Kaunteya, Nibattasvena Karmana, स्वभावजेन कौन्तेय निबद्धस्वेन कर्मणा स्वभावजेन कौन्तेय निबद्धस्वेन कर्मणा स्वभावजेन कौन्तेय निबद्धस्वेन कर्मणा स्वभावजेन कौन्तेय निबद्धस्वेन कर्मणा कर्तुं नेच्छसि यन्मोहात् कर्तुं नेच्छसि यन्मोहात् कर्तुं नेच्छसि यन्मोहात् करिष्यस्य वशोऽपि तत् करिष्यस्य वशोऽपि तत् करिष्यसि वशोऽपि तत् कर्तुं नेच्छसि यन्मोहात् करिष्यसि वशोऽपि तत् कर्तुं नेच्छसि यन्मोहात् करिष्यस्य वशोऽपि तत् कर्तुं नेच्छसि यन्मोहात् करिष्यसि वशोऽपि तत् कर्तुं नेच्छसि यन्मोहात् करिष्यस्य वशोऽपि तत् कर्तुं नेच्छसि यन्मोहात् करिष्यस्य वशोऽपि तत् स्वभावजेन कौन्तेय निबद्धस्वेन कर्मणा कर्तुं नेच्छसि यन्मोहात् करिष्यस्य वशोऽपि तत्. Please like and share this video because you could be instrumental in helping someone around the world recite the Srimad Bhagavad Gita, thereby helping them to have a life of unending opulence, victory and prosperity. This is mentioned in chapter 18, sloka 78. Yes, don't forget to buy my book, Leadership Can Be Child's Play. Namaste.